श्रीनवग्रह कवचम् ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु
कंठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सप्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कंठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सप्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कंठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु
जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु
नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कंठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कंठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पान्तु सर्वे ग्रहा शुभ
शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः
सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्य समन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्ष्यां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्य समन्विता। काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत्। बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्ष्यां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां
सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे
कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्य समन्विता काकवन्द्या जन्मवन्द्या मृतवत्सा च या भवेत् बहुवपत्न्या जीववत्सा कवचस्य प्रसादतः।